एकपञ्चाशत् सर्गः हनुमत् उपदेशः तं समीक्ष्य महासत्त्वं सत्त्ववान् हरिसत्तमः वाक्यमर्थवदव्यग्रः तमुवाच दशाननम् अहं सुग्रीवसन्देशात् इह प्राप्तस्तवालयं राक्षसेन्द्रहरीशस्त्वां भ्राता कुशलमब्रवीत् भ्रातुश्रुणु समादेशं सुग्रीवस्य महात्मनः धर्मार्थोपहितं वाक्यं इह चामुत्र चक्षणं राजा दशरथो नाम रथकुञ्जरवाजिमान् पितेव बन्धुर्लोकस्य सुरेश्वर समद्युतिः ज्येष्ठस्तस्य महाबाहुः पुत्रप्रियकरप्रभुः पितुर्निदेशान्निष्क्रान्तः प्रविष्टो दण्डकावनं लक्ष्मणेन सह भ्रात्रा सीतया चापि भार्यया रामो नाम महातेजा धर्म्यं पन्थानमाश्रितः तस्य भार्या वने नष्टा सीतापतिमनुव्रता वैदेहस्य सुताराज्ञो जनकस्य महात्मनः समार्गमाणस्तां देवीं राजपुत्रः सहानुजः ऋष्यमूकमनुप्राप्तः सुग्रीवेण समागतः तस्य तेन प्रतिज्ञातं सीतायाः परिमार्गणं सुग्रीवस्यापि रामेण हरिराज्यं निवेदितं ततस्तेन मृधे हत्वा राजपुत्रेण वालिनं सुग्रीवस्थापितो राज्ये हरिवृक्षाणां गणेश्वरः त्वया विज्ञातपूर्वश्च वाली वानरपुङ्गवः रामेण निहतस्सङ्ख्ये शरेणैकेन वानरः स सीतामार्गणे व्यग्रः सुग्रीवः सत्यसङ्गरः हरीन् सम्प्रेषयामास दिशः सर्वा हरीश्वरः तां हरीणां सहस्राणि शतानि नियुतानि च दिक्षु सर्वासु मार्गन्ते ह्यधश्चोपरि चाम्बरे वैनतेयसमाकेचित् केचित्तत्रानिलोपमाः असङ्गगतयः शीघ्रा हरिवीरा महाबलाः अहं तु हनुमान्नाम मारुतः सौरसस्सुतः सीतायास्तु कृते तूर्णं शतयोजनमायतं समुद्रं लङ्घयित्वैव तां दिदृक्षुरिहागतः भ्रमता च मया दृष्टा गृहे ते जनकात्मजा तद्भवान् द्रष्टुधर्मार्थः तपकृतपरिग्रहः परदारान्महाप्राज्ञ नोपरोद्धुं त्वमर्हसि न हि धर्मविरुद्धेषु बह्वपायेषु कर्मसु मूलघातिषु सज्जन्ते बुद्धिमन्तो भवद्विधाः कश्च लक्ष्मणमुक्तानां रामकोपानुवर्तिनां शरणामग्रतस्थातुं शक्तो देवासुरेष्वपि न चापि त्रिषु लोकेषु राजन्विद्येत कश्चन राघवस्य व्यलीकं यः कृत्वा सुखमवाप्नुयात् तत् त्रिकालहितं वाक्यं धर्म्यमर्थानुबन्धि च मन्यस्व नरदेवाय जानकी प्रतिदीयतां दृष्टा हीयं मया देवी लब्धं सदिह दुर्लभम् उत्तरं कर्म यच्छेषं निमित्तं तत्र राघवः लक्षितेयं मया सीता तथा शोकपरायणा गृह्ययां नाभिजानासि पञ्चास्यामिव पन्नगीं नेयं जरयितुं शक्या सासुरैरमरैरपि विषसंसृष्टमत्यर्थं भुक्तमन्नमिवोजसा तपःसन्तापलब्धस्ते योऽयं धर्मपरिग्रहः न स नाशयितुं न्याय्य आत्मप्राणपरिग्रहः अवध्यतां तपोभिर्यां भवान् समनुपश्यति आत्मनः सासुरैर्देवैः हेतुस्तत्राप्ययं महान् सुग्रीवो न हि देवोऽयं नासुरो न च राक्षसः न दानवो न गन्धर्वो न यक्षो न च पन्नगः तस्मात् प्राणपरित्राणं कथं राजन् करिष्यसि
ननु धर्मोपसंहारम् अधर्मफलसंहितम् तदेव फलमन्वेति धर्मश्चाधर्मनाशनः प्राप्तं धर्मफलं धावत् भवता नात्र संशयः फलमस्याप्यधर्मस्य क्षिप्रमेव प्रपत्स्यसे जनस्थानवधं बुद्ध्वा बुद्ध्वा वालिवधं तथा रामसुग्रीवसख्यं च बुद्ध्यस्वहितमात्मनः कामं खल्वहमप्येकः सवाजिरथकुञ्जरां लङ्कां नाशयितुं शक्तः तस्यैष तु न निश्चयः रामेण हि प्रतिज्ञातं हर्युक्षगणसन्निधौ उत्सादनममित्राणां सीतायैस्तु प्रदर्शिता अपकुर्वन् हि रामस्य साक्षादपि पुरन्दरः न सुखं प्राप्नुयादन्यः किं पुनस्त्वदिधो जनः यां सीतेत्यभिजानासि येयं तिष्ठति ते वशे कालरात्रीति तां विद्धि सर्वलङ्का विनाशिनीं तदलं कालपाशेन सीताविग्रहरूपिणा स्वयं स्कन्दावसक्तेन क्षममात्मनि चिन्त्यतां सीतायास्तेजसा दग्धां रामकोपप्रपीडिताम् दह्यमानामिमां पश्य पुरीं साटप्रतोलिकां स्वानि मित्राणि मन्त्रींश्च ज्ञातीन् भ्रातृन् सुतान् हितान् भोगान् दारांश्च लङ्कां च मा विनाशमुपानय सत्यं राक्षसराजेन्द्र शृणुष्व वचनं मम रामदासस्य दूतस्य वानरस्य विशेषतः सर्वान् लोकान् सुसंहृत्य सभूतान् सचराचरान् पुनरेव तथा स्रष्टुं शक्तो रामो महायशाः देवासुरनरेन्द्रेषु यक्षरक्षो गणेषु च विद्याधरेषु सर्वेषु गन्धर्वेषु रगेषु च सिद्धेषु किन्नरेन्द्रेषु पतत्रिषु च सर्वतः सर्वभूतेषु सर्वत्र सर्वकालेषु नास्ति सः यो रामं प्रति युध्येत विष्णुतुल्यपराक्रमं सर्वलोकेश्वरस्यैवं कृत्वा विप्रियमीदृशं रामस्य राजसिंहस्य दुर्लभं तव जीवितं देवाश्च दैत्याश्च निशाचरेन्द्र गन्धर्वविद्याधरनागयक्षाः रामस्य लोकत्रयनायकस्य स्थातुं न शक्ताः समरेषु सर्वे ब्रह्मा स्वयंभूश्चतुराननो वा रुद्रस्त्रिनेत्रस्त्रिपुरान्तको वा इन्द्रो महेन्द्रसुरनायको वा त्रातुं न शक्ता युधिरामवध्यं ससौष्टवोपेतमदीनवादिनः कपेर्निशम्या प्रतिमो प्रियं वचः दशाननः कोपविवृत्तलोचनः समाधिशत्तस्य वधं महाकपेः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे हनुमत् उपदेशो नाम एकपञ्चाशः सर्गः द्विपञ्चाशः सर्गः दूतवधनिवारणं तस्य तद्वचनं श्रुत्वा वानरस्य महात्मनः आज्ञापयत्तस्य वधं रावणक्रोधमूर्च्छितः वधे तस्य समाज्ञप्ते रावणेन दुरात्मना निवेदितवतो दौत्यं नानुमेने विभीषणः तं रक्षोधिपतिं क्रुद्धं तच्च कार्यमुपस्थितं विदित्वा चिन्तयामास कार्यं कार्यविधौ स्थितः निश्चितार्थस्ततः साम्ना पूज्यं शत्रुजिदग्रजम् उवाच हितमत्यर्थं वाक्यं वाक्यविशारदः क्षमस्वरोषं त्यज राक्षसेन्द्र प्रसीद मत्वाक्यमिदं शृणुष्व वधं न कुर्वन्ति परावरज्ञा दूतस्य सन्तो वसुधाधिपेन्द्रः राजधर्मविरुद्धं च लोकवृत्तेश्च गर्हितं तव चासदृशं वीर कपेरस्य प्रमापणं
धर्मज्ञश्च कृतज्ञश्च राजधर्मविशारदः परावरज्ञो भूतानां त्वमेव परमार्थवित् गृह्यन्ते यदि रोषेण त्वादृशोऽपि विपश्चितः ततःशास्त्रविपश्चित्त्वं श्रमयेव हि केवलं तस्मात् प्रसीद शत्रुघ्न राक्षसेन्द्रदुरासदा युक्तायुक्तं विनिश्चित्य दूते दण्डो विधीयतां विभीषणवच श्रुत्वा रावणो राक्षसेश्वरः रोषेण महताविष्टो वाक्यमुत्तरमब्रवीत् न पापानां वधे पापं विद्यते शत्रुसूदना तस्मादेनं वधिष्यामि वानरं पापकारिणम् अधर्ममूलं बहुरोषयुक्तम् अनार्यजुष्टं वचनं निशम्य उवाच वाक्यं परमार्थतत्त्वं विभीषणो बुद्धिमतां वरिष्ठः प्रसीदलङ्केश्वरराक्षसेन्द्र धर्मार्थयुक्तं वचनं शृणुष्व दूतानवध्यान् समरेषु राजन् सर्वेषु सर्वत्र वदन्ति सन्तः असंशयं शत्रुरयं प्रवृद्धः कृतं ह्यनेनाप्रियमप्रमेयं न दूतवध्यां प्रवदन्ति सन्तो दूतस्य दृष्टा बहवो हि दण्डाः वैरूप्यमङ्गेषु कशाभिघातो मौण्ड्यं तथा लक्षणसन्निपातः एतान् हि दूते प्रवदन्ति दण्डान् वधस्तु दूतस्य ननश्रुतोऽपि कथं च धर्मार्थविनीतबुद्धिः परावरप्रत्ययनिश्चितार्थः भवद्विधः कोपवशे हि तिष्ठेत् कोपं नियच्छन्ति हि सत्त्ववन्तः न धर्मवादे न च लोकवृत्ते न शास्त्रबुद्धिग्रहणेषु चापि विद्येत कश्चित्तव वीरतुल्यः त्वं ह्युत्तमः सर्वसुरासुराणां शूरेण वीरेण निशाचरेन्द्र सुरासुराणामपि दुर्जयेन त्वया प्रगल्भाः सुरदैत्यसङ्घा जिताश्च युद्धेष्वसकृन्नरेन्द्राः इत्थं विदस्यामरदैत्यशत्रोः शूरस्य वीरस्य तवाजितस्य कुर्वन्ति मूढा मनसो व्यलीकम् प्राणैर्वियुक्ता ननु ये पुराते न चाप्यस्य कपेर्घाते कञ्चित् पश्याम्यहं गुणं तेष्वयं पात्यतां दण्डो यैरयं प्रेषितः कपिः साधुर्वा यदि वा साधुः परैरेष समर्पितः ब्रुवन् परार्थं परवान् न दूतो वधमर्हति अपि चास्मिन्हते राजन् नान्यं पश्यामि खेचरम् इह यः पुनरागच्छेत् परं पारं महोदधेः तस्मान्नास्य वधे यत्नः कार्यपरपुरञ्जया भवान् सेन्द्रेषु देवेषु यत्नमास्थातुमर्हति अस्मिन् विनष्टे न हि दूतमन्यम् पश्यामि यस्तौ नरराजपुत्रौ युद्धाय युद्धप्रिय दुर्विनीता उद्योजये दीर्घपथावरुद्धौ पराक्रमोत्साहमनस्विनां च सुरासुराणामपि दुर्जयेन त्वया मनोनन्दन नैरृतानां युद्धाय तिर्नाशयितुं न युक्ता हिताश्च शूराश्च समाहिताश्च कुलेषु जाताश्च महागुणेषु मनस्विनः शस्त्रभृतां वरिष्ठाः कोट्यग्रतस्ते सुभृताश्च योधाः तदेकदेशेन बलस्य तावत् केचित्तवादेशकृतोऽभियान्तु तौ राजपुत्रो विनिगृह्य मूढौ परेषु ते भावयितुं प्रभावं निशाचराणामधिपोऽनुजस्य विभीषणस्योत्तमवाक्यमिष्टं जग्राहबुद्ध्या सुरलोकशत्रुः महाबलो राक्षसराजमुख्यः
क्रोधं च जातं हृदये निरुध्य विभीषणोक्तं वचनं सुपूज्य उवाच रक्षोधिपतिर्महात्मा विभीषणं शस्त्रभृतां वरिष्ठं इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुंदरकांडे दूतवधनिवारणं नाम त्रिपञ्चाशत्सर्गः पावकशैत्यं तस्य तद्वचनं श्रुत्वा दशग्रीवो महात्मनः देशकालहितं वाक्यं भ्रातुरुत्तरमब्रवीत् सम्यगुक्तं हि भवता दूतवध्या विगर्हिता अवश्यं तु वधादन्यः क्रियतामस्य निग्रहः कपीनां किल लाङ्गूलम् इष्टं भवति भूषणं तदस्य दीप्यतां शीघ्रं तेन दग्धेन गच्छतु ततः पश्यन्त्विमं दीनम् अङ्गवैरूप्यकर्षितं समित्रज्ञातयः सर्वे बान्धवाः ससुहृज्जनाः आज्ञापयद्राक्षसेन्द्रः पुरं सर्वं सचत्वरं लाङ्गूलेन प्रदीप्तेन रक्षोभिः परिणीयतां तस्य तद्वचनं श्रुत्वा राक्षसाः कोपकर्कशाः वेष्टयन्ति स्म लाङ्गूलं जीर्णैः कार्पासकैः पटैः संवेष्ट्यमाने लाङ्गूले व्यवर्धत महाकपिः शुष्कमिन्धनमासाद्य वनेष्विव हुताशनः तैलेन परिषिच्याथ तेऽग्निं तत्रावपातयन् लाङ्गूलेन प्रदीप्तेन राक्षसां स्थानपातयत् स तु रोषपरीतात्मा बालसूर्यसमाननः लाङ्गूलं सम्प्रदीप्तं तत् दृष्ट्वा तस्य हनूमतः सहस्त्रीबालवृद्धाश्च जग्मुप्रीता निशाचराः स भूयः सङ्गतैः क्रूरै राक्षसैर्हरिसत्तमः निबद्धकृतवान् वीरः तत्कालसदृशीं मतिं कामं खलु न मे शक्ता निबद्धस्यापि राक्षसाः छित्त्वा पाशान् समुत्पत्य हन्यामहमिमान् पुनः यदि भर्तृहितार्थाय चरन्तं भर्तृशासनात् बध्नत्येते दुरात्मानो न तु मे निष्कृतिकृता सर्वेषामेव पर्याप्तो राक्षसानामहं युधि रामस्य किं तु प्रीत्यर्थं विषहिष्येऽहमीदृशं लङ्काचारयितव्या वै पुनरेव भवेदिति रात्रौ न हि सदृष्टा मे दुर्गकर्मविधानतः अवश्यमेव द्रष्टव्या मया लङ्का निशाक्षये कामं बन्धैश्च मे भूयः पुच्छस्योद्दीपनेन च पीडां कुर्वन्तु रक्षांसि न मेऽस्ति मनसश्रमः ततस्ते संवृताकारं सत्त्ववन्तं महाकपिं परिगृह्य ययुर्हृष्टा राक्षसाः कपिकुञ्जरं शङ्खभेरीनिनादैश्च घोषयन्तः स्वकर्मभिः राक्षसाः क्रूरकर्माणः चारयन्ति स्म तां पुरीम् अन्वीयमानो रक्षोभिः ययौ सुखमरिन्दमः हनूमांश्चारयामास राक्षसानां महापुरीम् अथा पश्यद्विमानानि विचित्राणि महाकपिः संवृतान् भूमिभागांश्च सुविभक्तांश्च चत्वरान् वीथीश्च गृहसम्बाधाः कपिशृङ्गाटकानि च तथा रथ्योपरथ्याश्च तथैव च गृहान्तरान् गृहांश्च मेघसङ्काशान् ददर्शपवनात्मजः चत्वरेषु चतुष्केषु राजमार्गे तथैव च घोषयन्ति कपिं सर्वे चारयित्येव राक्षसाः
स्त्री बाल वृद्धा निर्जग्मु तत्र तत्र कुतूहलात् तं प्रदीपितलांगूलं हनुमन्तं दिदृक्षवः दीप्यमाने ततस्तस्य लांगूलाग्रे हनुमतः राक्षस्यस्ताविरूपाख्यः शंशुरदेव्यास्तदप्रियं यस्त्वया कृतसंवादः सीते ताम्रमुखकपिः लांगूलेन प्रदीप्तेन स एष परिणीयते श्रुत्वा तद्वचनं क्रूरं आत्मापहरणोपमं वैदेही शोकसंतप्ता हुताशनमुपागमत् मंगलाभिमुखी तस्य सा तदासीन्महाकपेः उपतस्ते विशालाक्षी प्रयता हव्यवाहनम् यद्यस्ति पतिशुश्रूषा यद्यस्ति चरितं तपः यदि वास्त्येकपत्नीत्वं शीतो भव हनुमतः यदि कश्चित् अनुक्रोशः तस्य मय्यस्ति धीमतः यदि वा भाग्यशेषो मे शीतो भव हनुमतः यदि मां वृत्तसंपन्नां तत्समागमलालसां स विजानाति धर्मात्मा शीतो भव हनुमतः यदि मां तारयेदार्यः सुग्रीवः सत्यसंगरः अस्माद्दुःखाम्बुसंरोधात् शीतो भव हनुमतः ततस्तीक्ष्णार्चिरव्यग्रः प्रदक्षिणशिखो नलः जज्वालमृगशाबाक्ष्याः शंसन्निव शिवं कपेः हनुमज्जनकश्चापि पुच्छानलयुतो निलः ववौ स्वास्थ्यकरो देव्याः प्रालेयानिलशीतलः दह्यमाने च लांगूले चिन्तयामास वानरः प्रदीप्तोऽग्निरयं कस्मात् न मां दहति सर्वतः दृश्यते च महाज्वालो न करोति च मेरुजं शिशिरस्येव सम्पातो लांगूलाग्रे प्रतिष्ठितः अथवा त्यदिदं व्यक्तं यद्दृष्टं प्लवता मया रामप्रभावादाश्चर्यं पर्वतसरितां पतौ यदि तावत्समुद्रस्य मैनाकस्य च धीमतः रामार्थं सम्भ्रमस्तादृक् किमग्निर्न करिष्यति सीतायाश्चानृशंस्येन तेजसा राघवस्य च पितुश्च मम सख्येन न मां दहति पावकः भूयस्स चिन्तयामास मुहूर्तं कपिकुञ्जरः उत्पपाताथ वेगेन ननाद च महाकपिः पुरद्वारं ततः श्रीमान् शैलशृङ्गमिवोन्नतं विभक्तरक्षःसंबाधम् आससादानिलात्मजः स भूत्वा शैलसंकाशः क्षणेन पुनरात्मवान् ह्रस्वतां परमां प्राप्तो बन्धनान्यवशातयत् विमुक्तश्चाभवच्छ्रीमान् पुनः पर्वतसन्निभः वीक्षमाणश्च ददृशे परिघं तोरणाश्रितं सतं गृह्य महाबाहुः कालाय सपरिष्कृतं रक्षिणस्तान् पुनः सर्वान् सूदयामास मारुतिः सतान्निहत्वा रणचण्डविक्रमः समीक्षमाणः पुनरेव लङ्कां प्रदीप्तलाङ्गूलकृतार्चिमाली प्रकाशतादित्य इवार्चिमाली इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुंदरकांडे पावकशैत्यं नाम त्रिपञ्चाशत्सर्गः चतुःपञ्चाशत्सर्गः लंकादाहः वीक्षमाणस्ततो लंकां कपिकृतमनोरथः वर्धमानसमुत्साहः कार्यशेषमचिन्तयत् किं नु खल्ववशिष्ठं मे कर्तव्यमिह साम्प्रतं यदेषां रक्षसां भूयः सन्तापजननं भवेत् वनं तावत् प्रमथितं प्रकृष्टा राक्षसाहताः
बलैकदेशक्षपितः शेषं दुर्ग विनाशनं दुर्गे विनाशिते कर्म भवेत् सुखपरिश्रमं अल्पयत्नेन कार्येऽस्मिन् मम स्यात् सफलश्रमः यो ह्ययं मम लाङ्गूले दीप्यते हव्यवाहनः अस्य सन्तर्पणं न्याय्यं कर्तुमेभिर्गृहोत्तमैः ततः प्रदीप्तलाङ्गूलः सविद्युदिवतो यदः भवनाग्रेषु लङ्काया विचचार महाकपिः गृहाद् गृहं राक्षसानाम् उद्यानानि च वानरः वीक्षमाणो ह्यसंत्रस्तः प्रासादांश्च चचारसः अवप्लुत्य महावेगः प्रहस्तस्य निवेशनम् अग्निं तत्र स निक्षिप्य श्वसनेन समो बली ततोऽन्यत्पुप्लुवे वेश्म महापार्श्वस्य वीर्यवान् मुमोच हनुमानग्निं कालानलशिखोपमम् वज्रदंष्ट्रस्य च तथा पुप्लुवे स महाकपिः शुकस्य च महातेजाः सारणस्य च धीमतः तथा चेन्द्रजितो वेश्म ददाह हरियूथपः जम्बुमाले सुमालेश्च ददाह भवनं ततः रश्मिकेतोश्च भवनं सूर्यशत्रोस्तथैव च ह्रस्वकर्णस्य दंष्ट्रस्य रोमशस्य च रक्षसः युद्धोन्मत्तस्य मत्तस्य ध्वजग्रीवस्य रक्षसः विद्युज्जिह्वस्य घोरस्य तथा हस्तिमुखस्य च करालस्य विशालस्य शोणिताक्षस्य चैव हि कुम्भकर्णस्य भवनं मकराक्षस्य चैव हि यज्ञशत्रोश्च भवनं ब्रह्मशत्रोस्तथैव च नरान्तकस्य कुम्भस्य नुकुम्भस्य दुरात्मनः वर्जयित्वा महातेजा विभीषणगृहं प्रति क्रममाणक्रमेणैव ददाह हरिपुङ्गवः तेषु तेषु महार्हेषु भवनेषु महायशाः गृहेष्वृद्धिमतां वृद्धिं ददाह स महाकपिः सर्वेषां समतिक्रम्य राक्षसेन्द्रस्य वीर्यवान् आससादाथ लक्ष्मीवान् रावणस्य निवेशनं ततस्तस्मिन् गृहे मुखे नानारत्नविभूषिते मेरुमन्दरसंकाशे सर्वमङ्गलशोभिते प्रदीप्तमग्निमुत्सृज्य लाङ्गूलाग्रे प्रतिष्ठितं ननादहनुमान्वीरो युगान्ते जलदो यथा श्वसनेन च संयोगात् अतिवेगो महाबलः कालाग्निरिव सन्दीप्तः प्रावर्धत हुताशनः प्रवृद्धमग्निं पवनः तेषु वेश्मस्वचारयत् अभूच्छ्वसनसंयोगात् अतिवेगो हुताशनः तानि काञ्चन जालानि मुक्तामणिमयानि च भवनानि व्यशीर्यन्त रत्नवन्ति महान्ति च तानि भग्नविमानानि निपेतुर्धरणीतले भवनानीव सिद्धानाम् अम्बरात् पुण्यसंक्षये संजज्ञे तुमुलशब्दो राक्षसानां प्रधावतां स्वगृहस्य परित्राणे भग्नोत्साहोर्जितश्रियां नूनमेषोऽग्निरायातः कपिरूपेण हायिति क्रन्दन्त्यः सहसा पेतुः स्तनन्धयधरा स्त्रियः काश्चिद् अग्निपरीताङ्ग्यो हर्म्येभ्यो मुक्तमूर्धजाः पतन्त्यो रेजिरेभ्रेभ्यः सौदामिन्य इवाम्बरात् वज्रविद्रुमवैदूर्यमुक्ता रजतसंहितान् विचित्रान् भवनाद्धातून् स्यन्दमानान् ददर्शसः नाग्निस्तृप्यति काष्ठानां तृणानां च यथा तथा हनुमान् राक्षसेन्द्रेणां वधे किञ्चिन्न तृप्यति नाग्नेर्नापि विशस्तानां राक्षसानां वसुन्धरा न हनुमद्विशस्तानां राक्षसानां वसुन्धरा क्वचित् किंशुकसंकाशाः
क्वचित् शाल्मलिसन्निभाः क्वचित् कुङ्कुमसङ्काशाः शिखावह्नेश्च काशिरे हनुमता वेगवता वानरेण महात्मना लङ्कापुरं प्रदग्धं तत् रुद्रेण त्रिपुरं यथा ततस्तु लङ्कापुरपर्वताग्रे समुत्थितो भीमपराक्रमोऽग्निः प्रसार्य चूडावलयं प्रदीप्तो हनुमता वेगवता विसृष्टः युगान्तकालानलतुल्यवेगः समारुतोऽग्निर्ववृधे दिवि स्पृक् विधूमरश्मिर्भवनेषु सक्तो रक्षशरीराज्य समर्पितार्चिः आदित्यकोटिसदृशस्सु तेजा लङ्कां समस्तां परिवार्य तिष्ठन् शब्दैरनेकैरशिनिप्रगृढैः भिन्दन्निवाण्डं प्रबभौ महाग्निः तत्राम्बरादग्निरतिप्रवृद्धो रुक्षप्रभक्किंशुकपुष्पचूडः निर्वाणधूमाकुलराजयश्च नीलोत्पलाभा प्रचकाशिरेभ्राः वज्रीमहेन्द्रस्त्रिदशेश्वरो वा साक्षाद्यमो वा वरुणो निलो वा रुद्रोऽग्निरर्को धनदश्च सोमो न वानरोऽयं स्वयमेव कालः किं ब्रह्मणः सर्वपितामहस्य सर्वस्य धातुश्चतुराननस्य इहागतो वानररूपधारी रक्षोपसंहारकरः प्रकोपः किं वैष्णवं वा कपिरूपमेत्य रक्षो विनाशाय परं सुतेजः अनन्तमव्यक्तमचिन्त्यमेकं स्वमायया साम्प्रतमागतं वा इत्येव भूचुर्वो बहवो विशिष्टा रक्षो गणास्तत्र समेत्य सर्वे सप्राणिसङ्घां सगृहां सवृक्षां दग्धां पुरीं तां सहसा समीक्ष्य ततस्तु लङ्का सहसा प्रदग्धा स राक्षसा शाश्वरथा स नागा सपक्षिसङ्घा समृगा सवृक्षा रुरोददीना तुमुलं शशब्दम् हातातहा पुत्रककान्तमित्र हा जीवितं भोगयुतं सुपुण्यं रक्षोभिरेवं बहुधा ब्रुवद्भिः शब्दकृतो घोरतरस्सु भीमः हुताशनज्वालसमावृता सा हतप्रवीरा परिवृत्तयोधा हनुमतक्रोधफलाभिभूता बभूव शापोपहतेन लङ्का स सम्भ्रमत्रस्तविषण्णराक्षसां समुज्ज्वलज्ज्वालहुताशनाङ्कितां ददर्शलङ्कां हनुमान्महामनाः स्वयम्भुकोपापहतामिवावनिं भङ्क्त्वा वनं पादपरत्नसङ्कुलं हत्वा च रक्षांसि महान्ति संयुगे दग्धा पुरीं तां गृहरत्नमालिनीं तस्थौ हनुमान् पवनात्मजकपिः त्रिकूटशृङ्गाग्रतले विचित्रे प्रतिष्ठितो वानरराजसिंहः प्रदीप्तलाङ्गूलकृतार्चिमाली व्यराजतादित्य इवांशुमाली स राक्षसांस्तान् सुबहुंश्च हत्वा वनं च भङ्क्त्वा बहुपादपं तत् विसृज्य रक्षो भवनेषु चाग्निं जगामरामं मनसा महात्मा ततस्तु तं वानरवीरमुख्यं महाबलं मारुततुल्यवेगं महामतिं वायुसुतं वरिष्ठं प्रतुष्टुवर्देवगणाश्च सर्वे भङ्क्त्वा वनं महातेजा हत्वा रक्षांसि संयुगे दग्ध्वा लङ्कापुरीं रम्यां रराजसमहाकपिः तत्र देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः दृष्ट्वा लङ्कां प्रदग्धां तां विस्मयं परमं गताः तं दृष्ट्वा वानरश्रेष्ठं हनुमन्तं महाकपिं कालाग्निरिति सञ्चिन्त्य सर्वभूतानि तत्र सुः देवाश्च सर्वे मुनिपुङ्गवाश्च गन्धर्वविद्याधरकिन्नराश्च भूतानि सर्वाणि महान्ति तत्र जग्मुपरां प्रीतिम् अतुल्यरूपां
इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशति सहस्रिकायां संहितायां सुंदरकांडे लंकादाहो नाम चतुःपञ्चाशत् सर्गः। पञ्चपञ्चाशत् सर्गः। हनुमत् विभ्रमः। लंकां समस्तां संदीप्य लांगूलाग्निं महाबलः निर्वापयामास तदा समुद्रे हरिसत्तमः। संदीप्यमानां विध्वस्तां त्रस्तरक्षोगणां पुरीं अवेक्ष्य हनुमां लंकां चिन्तयामास वानरः। तस्याभूत् सुमहांस्त्रासः कुत्साचात्मन्यजायत। लंकां प्रदहता कर्म किंस्वित् कृतमिदं मया। धन्यास्ते पुरुषश्रेष्ठा ये बुद्ध्या कोपमुत्थितं निरुन्धन्ति महात्मानो दीप्तमग्निमिवाम्भसा। क्रुद्ध पापं न कुर्यात् कक्रुद्धो हन्यात् गुरुनपि। क्रुद्ध परुषया वाचा नरः साधूनधिक्षिपेत्। वाच्यावाच्यं प्रकुपितो न विजानाति कर्हिचित्। नाकार्यमस्ति क्रुद्धस्य नावाच्यं विद्यते क्वचित्। यः समुत्पतितं क्रोधं क्षमयैव निरस्यति। यथोरगस्त्वचं जीर्णां स वै पुरुष उच्यते। धिगस्तु मां सुदुर्बुद्धिं निर्लज्जं पापकृत्तमम्। अचिन्त्ययित्वा तां सीताम् अग्निदं स्वामिघातकम्। यदि दग्धा त्वियं लंका नूनमार्यापि जानकी। दग्धा तेन मया भर्तुः हतं कार्यम् अजानता। यथर्थमयमारम्भः तत्कार्यमवसादितं। मया हि दहता लंकां न सीता परिरक्षिता। ईषत् कार्यमिदं कार्यं कृतमासीन्न संशयः। तस्य क्रोधाभिभूतेन मया मूलक्षयकृतः। विनष्टा जानकी नूनं न ह्यदग्धप्रदृश्यते। लंकायां कश्चिदुद्देशः सर्वाभस्मीकृता पुरी। यदि तद्विहतं कार्यं मम प्रज्ञा विपर्ययात् इहैव प्राणसन्यासो ममापि ह्यद्य रोचते। किमग्नौ निपतां यद्य आहोस्विद्वडभामुखे। शरीरमाहोसत्त्वानां तद्मिसागरवासिनां कथं विजीवता शक्यो मया द्रष्टुं हरीश्वरः। तौ वा पुरुषशार्दूलौ कार्यसर्वं स्वघातिना। मया खलु तदेवेदं रोषदोषात् प्रदर्शितं। प्रथितं त्रिषु लोकेषु कपित्वम् अनवस्थितं। धिगस्तु राजसंभावम् अनीशमनवस्थितं। ईश्वरेणापि यद्रागान् मया सीता न रक्षिता। विनष्ठायां तु सीतायां तावुभो विनशिष्यतः। तयोर्विनाशे सुग्रीवः सबन्धुर्विनशिष्यति। एतदेव वच श्रुत्वा भरतो भ्रातृवत्सलः। धर्मात्मा सह शत्रुघ्नः कथं शक्ष्यति जीवितुम्। इक्ष्वाकुवंशे धर्मिष्ठे गते नाशमसंशयं। भविष्यन्ति प्रजाः सर्वाः शोकसन्तापपीडिताः। तदहं भाग्यरहितो लुप्तधर्मार्थसंग्रहः। रोषदोषपरीतात्मा व्यक्तं लोकविनाशनः। इति चिन्तयतस्तस्य निमित्यान्युपपेदिरे। पूर्वमप्युपलब्धानि साक्षात् पुनरचिन्तयत्। अथवा चारु सर्वाङ्गी रक्षिता स्वेन तेजसा। न नशिष्यति कल्याणी नाग्निरग्नौ प्रवर्तते। न हि धर्मात्मनस्तस्य भार्याममिततेजसः। स्वचारित्राभिगुप्तां तां स्प्रष्टुमर्हति पावकः। नूनं रामप्रभावेण वैदेह्या सुकृतेन च यन्मां दहनकर्मायं नादहद्धव्यवाहनः।
अत्रयाणां भरतादीनां भ्रातॄणां देवता चया रामस्य च मनःकान्ता सा कथं विनशिष्यति यद्वा दहनकर्मायं सर्वत्र प्रभुरव्ययः न मे दहति लाङ्गूलं कथमार्यां प्रधक्ष्यति पुनश्चाचिन्तयत्तत्र हनुमान् विस्मितस्तदा हिरण्यनाभस्य गिरेः जलमध्ये प्रदर्शनं तपसा सत्यवाक्येन अनन्यत्वाच्च भर्तरि अपि सा निर्दहेदग्निं न तामग्नि प्रधक्ष्यति स तथा चिन्तयंस्तत्र देव्या धर्मपरिग्रहं शुश्राव हनुमान् वाक्यं चारणानां महात्मनाम् अहो खलु कृतं कर्म दुष्करं हि हनुमता अग्निं विसृजता भीक्ष्णं भीमं राक्षससद्मनि प्रपलायितरक्षस्त्री बालवृद्धसमाकुला जनको लाहलाध्माता क्रन्दन्ती वाद्रिकन्दरे दग्धेयं नगरी सर्वा साटप्राकारतोरणा जानकी न च दग्धेति विस्मयोद्भुत एव नः इति शुश्राव हनुमान् वाचं ताम् अमृतोपमां बभूव चास्य मनसो हर्षस्तत्कालसम्भवः स निमित्तैश्च दृष्टार्थैः कारणैश्च महागुणैः ऋषिवाक्यैश्च हनुमान् अभवत्प्रीतमानसः ततः कपि प्राप्तमनोरथार्थः तामक्षतां राजसुतां विदित्वा प्रत्यक्षतस्तां पुनरेव दृष्ट्वा प्रतिप्रयाणाय मतिं चकार इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे हनुमद्विभ्रमो नाम पञ्चपञ्चाशत्सर्गः षट्पञ्चाशत्सर्गः प्रतिप्रयाणोत्पतनम् ततस्तां शिंशपामूले जानकीं पर्यवस्थिताम् अभिवाद्याब्रवीद्दिष्ट्या पश्यामि त्वामिहाक्षतां ततस्तं प्रस्थितं सीता वीक्षमाणा पुनः पुनः भर्तृस्नेहान्वितं वाक्यं हनूमन्तमभाषत काममस्य त्वमेवैकः कार्यस्य परिसाधने पर्याप्तपरवीरघ्न यशस्यस्ते बलोदयः शरैः सुसङ्कुलां कृत्वा लङ्कां परबलार्दनः मां नयेद्यदि काकुत्स्थः तत्तस्य सदृशं भवेत् तद्यथा तस्य विक्रान्तम् अनुरूपं महात्मनः भवेदाहवशूरस्य तथा त्वम् उपपादया तदर्थोपहितं वाक्यं प्रश्रितं हेतुसंहितं निशम्य हनुमांस्तस्य वाक्यमुत्तरमब्रवीत् क्षिप्रमेष्यति काकुत्स्थो हरिवृक्षप्रवरैर्वृतः यस्ते युधि विजित्यारीन् शोकं व्यपनयिष्यति एवमाश्वास्य वैदेहीं हनुमान् मारुतात्मजः गमनाय मतिं कृत्वा वैदेहीमभ्यवादयत् ततः स कपिशार्दूलः स्वामिसंदर्शनोत्सुकः आरुरोहगिरिश्रेष्ठम् अरिष्टमरिमर्दनः तुङ्गपद्मकजुष्टाभिः नीलाभिर्वनराजिभिः सोत्तरीयमिवाम्बोदैः शृङ्गान्तरविलम्बिभिः बोध्यमानमिव प्रीत्या दिवाकरकरैः शुभैः उन्मिषन्तमिवोद्धूतैः लोचनैरिव धातुभिः तोयो घनिस्वनेर्मन्त्रैः प्राधीतमिव सर्वतः प्रगीतमविस्पष्टैः नानाप्रस्रवणस्वनैः देवदारुभिरत्युच्चैः ऊर्ध्वबाहुमिव स्थितं प्रपातजलनिर्घोषैः प्राकृष्टमिव सर्वतः वेपमानमिव श्यामैः कम्पमानैः शरद्घनैः वेणुभिर्मारुतोद्धूतैः
कूजन्तमिव कीचकैः निश्वसन्तमिवामर्षात् घोरैराशीविषोत्तमैः निहारकृतगम्भीरैः ध्यायन्तमिव गह्वरैः मेघपादनिभैः पादैः प्रक्रान्तमिव सर्वतः जृम्बमाणमिवाकाशे शिखरैरभ्रशालिभिः कूटैश्च बहुधाकीर्णैः शोभितं बहुकन्दरैः सालतालाश्वकर्णैश्च वंशैश्च बहुभिर्वृतं लतावितानैर्विततैः पुष्पवद्भिरलं कृतं नानामृगगणाकीर्णं धातुनिष्यदभूषितं बहुप्रस्रवणोपेतं शिलाशञ्चयसङ्कटं महर्षियक्षगन्धर्व किन्नरोरगसेवितं लतापादपसंबाधं सिंहाद्युषितकन्दरं व्याघ्रसङ्घसमाकीर्णं स्वादुमूलफलोदकं तमारुरोह हनुमान् पर्वतं प्लवगोत्तमः रामदर्शनशीघ्रेण प्रहर्षेणाभिचोदितः तेन पादतलाक्रान्त रम्येषु गिरिसानुषु सघोषाः समशीर्यन्त शिलाश्चूर्णाकृतास्ततः सतमारुह्य शैलेन्द्रं व्यवर्धत महाकपिः दक्षिणादुत्तरं पारं प्रार्थयन् लवणाम्भसः अधिरुह्य ततो वीरः पर्वतं पवनात्मजः ददर्श सागरं भीमं मीनोरगनिषेवितं समारुत इवाकाशं मारुतस्यात्मसंभवः प्रपेदे हरिशार्दूलो दक्षिणादुत्तरं दिशं सतदा पीडितस्तेन कपिना पर्वतोत्तमः ररासहतैर्भूतैः प्रविशन् वसुधातलं कम्पमानैश्च शिखरैः पदद्भिरपि च द्रुमैः तस्योरुवेगोन्मथिताः पादपाः पुष्पशालिनः निपेतुर्भूतले रुग्णाः शक्रायुधहता इव कन्दरोदरसंस्थानां पीडितानां महोजसां सिंहानां निनदो भीमो नभो भिन्दन् हि शुश्रुवे स्रस्तव्याविद्धवसना व्याकुलीकृतभूषणाः विद्याधर्यः समुत्पेतुः सहसा धरणीधरात् अतिप्रमाणा बलिनो दीप्तजिह्वा महाविषाः निपीडितशिरोग्रीवा व्यवेष्टन्तमहाहयः किन्नरो रगगन्धर्व यक्षविद्याधरास्तदा पीडितं तं नगवरं त्यक्त्वा गगनमास्थिताः स च भूमिधरश्रीमान् बलिना तेन पीडितः स वृक्षशिखरोदग्रः प्रविवेशरसातलं दशयोजनविस्तारं स्त्रिशद्योजनमुच्छितः धरणां समतां यातः स बभूवधराधरः स लिलङ्घयिषुर्भीमं सलीलं लवणार्णवं कल्लोलास्फालवेलान्तम् उत्पपात नभो हरिः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे प्रतिप्रयाणोत्पतनं नाम षट्पञ्चाशत् सर्गः सप्तपञ्चाशत् सर्गः हनुमत्प्रत्यागमनम् स चन्द्रकुमुदं रम्यं सार्ककारण्डवं शुभं तिष्यश्रवणकादम्बम् अभ्रशैवालशाद्वलं पुनर्वसुमहामीनं लोहिताङ्गमहाग्रहम् ऐरावतमहाद्वीपं स्वातीहंसविलोलितं वातसङ्घातजालोर्मी चन्द्रांशुशिशिराम्बुमत् भुजङ्गयक्षगन्धर्व प्रबुद्धकमलोत्पलं हनुमान्मारुतगतिः महानौरिव सागरम् अपारम् अपरिश्रान्तः पुप्लुवे गगनार्णवं ग्रसमान इवाकाशं ताराधिपम् इवोल्लिखन् हरन्निवसनक्षत्रं गगनं सार्कमण्डलम्
मारुतस्यात्मज श्रीमाने कपिर्व्योमचरो महान् हनुमान् मेघजालानि विकर्षन्निव गच्छति पांडरारुणवर्णानि नीलमाञ्चिष्टकानि च हरितारुणवर्णानि महाभ्राणि च काशिरे प्रविशन्नभ्रजालानि निष्क्रामं पुनः पुनः प्रच्छन्नश्च प्रकाशश्च चंद्रमा इव लक्ष्यते विविधाभ्रघनापन्ना गोचरो धनलांबरः दृश्यादृश्यतनुर्वीरः तदा चंद्रायतेऽम्बरे तार्क्ष्यायमाणो गगने बभासे वायुनन्दनः दारयन् मेघबृन्दानि निष्पतं च पुनः पुनः नदन्नादेन महता मेघस्वन महास्वनः प्रवरान् राक्षसान् हत्वा नाम विश्राव्य चात्मनः आकुलाम नगरीं कृत्वा व्यथयित्वा च रावणम् अर्दयित्वा बलम घोरम वैदेहेमभिवाद्य च आजगाम महातेजाः पुनर्मध्येन सागरम् पर्वतेन्द्रम सुनाभम च समुत्पस्पृश्य वीर्यवान् ज्यामुक्त इव नराचो महावेगोभ्युपागतः स किञ्चिदनुसंप्राप्तः समालोक्य महागिरिं महेन्द्रं मेघसंकाशं ननाद हरिपुङ्गवः सपूरयामास कपिः दिशो दश समन्ततः नदन्नादेन महता मेघस्वन महास्वनः सतं देशमनुप्राप्तः सुहृद्दर्शनलालसः ननाद हरिशार्दूलो लांगूलं चाप्यकंपयते तस्य नानद्यमानस्य सुपर्णाचरिते पथि फलतीवास्य घोषेण गगनं सार्कमण्डलं ये तु तत्रोत्तरे तीरे समुद्रस्य महाबलाः पूर्वं संविष्ठिता शूरा वायुपुत्रदिधृक्षवः महतो वायुनुन्नस्य तोयदस्येव गर्जितं शुश्रुवुस्ते तदा घोषं ऊरुवेगं हनूमतः ते दीनवदनाः सर्वे शुश्रुवुक्काननौकसः वानरेन्द्रस्य निर्घोषं पर्जन्यनिनदोपमं निशम्य नदतो नादं वानरास्ते समन्ततः बभूवुरुत्सुकाः सर्वे सुहृद्दर्शनकाङ्क्षिणः जाम्बवां सुहरिश्रेष्ठः प्रीतिसंहृष्टमानसः उपामन्त्र्य हरिं सर्वान् इदं वचनमब्रवीत् सर्वथा कृतकार्योऽसौ हनुमान्नात्र संशयः न ह्यस्याकृतकार्यस्य नाद एवंविधो भवेत् तस्य बाहूरुवेगं च निनादं च महात्मनः निशम्य हरयो हृष्टाः समुत्पेतुस्ततस्ततः ते नगाग्रान्नगाग्राणि शिखराच्छिखराणि च प्रहृष्टाः समपद्यन्त हनूमन्तं दिदृक्षवः ते प्रीताः पादपाग्रेषु गृह्यशाखाः सुपुष्पिताः वासांसीव प्रशाखाश्च समाविध्यन्त वानराः गिरिगह्वरसं लीनो यथा गर्जति मारुतः एवं जगर्ज बलवान् हनूमान् मारुतात्मजः तमब्रघनसंकाशम् आपतन्तं महाकपिं दृष्ट्वा ते वानराः सर्वे तस्थु प्राञ्जलयस्तदा ततस्तु वेगवांस्तस्य गिरेर्गिरिनिभक्कपिः निपपातमहेन्द्रस्य शिखरे पादपाकुले हर्षेणापूर्यमाणोऽसौ रम्ये पर्वतनिर्झरे छिन्नपक्ष इवाकाशात् पपातधरणीधरः ततस्ते प्रीतमनसः सर्वे वानरपुङ्गवाः हनुमन्तं महात्मानं परिवार्योपतस्थिरे परिवार्य च ते सर्वे परां प्रीतिमुपागताः प्रहृष्टवदनाः सर्वे
तमरोगमुपागतम् उपायनानि चादाय मूलानि च फलानि च प्रत्यर्चयन् हरिश्रेष्ठं हरयो मारुतात्मजं हनुमांस्तु गुरून् वृद्धान् जाम्बवत् प्रमुखांस्तदा कुमारमंगदं चैव सोवन्दत महाकपिः सताभ्यां पूजितः पूज्यः कपिभिश्च प्रसादितः दृष्टा सीतेति विक्रांतः संक्षेपेण न्यवेदयत् निशसाद च हस्तेन गृहीत्वा वालिनः सुतं रमणीये वनोद्देशे महेन्द्रस्य गिरेस्तदा हनुमान ब्रवीद्दृष्टः तदा तान् वानरर्षभान् अशोकवनिका संस्था दृष्टा सा जनकात्मजा रक्ष्यमाणा सुघोराभिः राक्षसीभिरनिन्दिता एकवेणीधरादीना रामदर्शनलालसा उपवासपरिश्रान्ता जटिला मलिनाकृशा ततो दृष्टेति वचनं महार्तममृतोपमं निशम्य मारुते सर्वे मुदिता वानराभवन् श्वेलन्त्यन्ये नदन्त्यन्ये गर्जन्त्यन्ये महाबलाः चक्रुक्किलिकिलामन्ये प्रतिगर्जन्ति चापरे केचित् उच्छ्रितलाङ्गूलाः प्रहृष्टाक्कपिकुञ्जराः अञ्चितायत दीर्घाणि लाङ्गूलानि प्रविव्यधुः अपरे च हनूमन्तं वानरावारणोपमम् आप्लुत्य गिरिशृङ्गेभ्यः संस्पृशन्ति स्म हर्षिताः उक्तवाक्यं हनूमन्तम् अङ्गदस्तमथा ब्रवीत् सर्वेषां हरिवीराणां मध्ये वाचमनुत्तमां सत्त्वे वीर्ये न ते कश्चित् समो वानर विद्यते यदवप्लुत्य विस्तीर्णं सागरं पुनरागतः जीवितस्य प्रदातानः त्वमेको वानरोत्तमा त्वत्प्रसादात् समेष्यामः सिद्धार्था राघवेण तु अहो स्वामिनि ते भक्तिः अहो वीर्यमहो धृतिः दिष्ट्या दृष्टा त्वया देवी रामपत्नी यशस्विनी दिष्ट्या त्यक्षति काकुत्स्थः शोकं सीता वियोगजम् ततोऽङ्गदं हनूमन्तं जाम्बवन्तं च वानराः परिवार्य प्रमुदिता भेजिरे विपुला शिलाः श्रोतृकामाः समुद्रस्य लङ्घनं वानरोत्तमाः दर्शनं चापि लङ्कायाः सीताया रावणस्य च तस्थु प्राञ्जलयः सर्वे हनूमद्वदनोत्मुखाः तस्थो तत्रांगद श्रीमान् वानरैर्बहुभिर्वृतः उपास्यमानो विबुधैः दिविदेवपतिर्यथा हनुमता कीर्तिमता यशस्विना तथांगदेवांगदबद्धबाहुना मुदा तदाध्यासितमुन्नतं महत् महीधराग्रं ज्वलितं श्रियाभवत् इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुंदरकांडे हनुमत् प्रत्यागमनं नाम सप्तपञ्चाशः सर्गः अष्टपञ्चाशः सर्गः हनुमद्वृत्तानुकथनं ततस्तस्य गिरे शृङ्गे महेन्द्रस्य महाबलाः हनुमत् प्रमुखा प्रीतिं हरयो जग्मुरुत्तमां तं ततः प्रीतिसंहृष्टः प्रीतिमन्तं महाकपिं जाम्बवान् कार्यवृत्तान्तम् अपृच्छदनिलात्मजं कथं दृष्टा त्वया देवी कथं वा तत्र वर्तते तस्यां वास कथं वृत्तः क्रूरकर्मादशाननः तत्त्वतः सर्वमेतन्नः प्रब्रूहि त्वं महाकपे सम्मार्गिता कथं देवी किं च सा प्रत्यभाषता श्रुतार्ताश्चिन्तयिष्यामो भूयः कार्यविनिश्चयं यश्चार्तस्तत्र वक्तव्यो
गतैरस्माभिरात्मवान् रक्षितव्यं च यत्तत्र तद्भवान् व्याकरोतुनः स नियुक्तस्ततस्तेन सम्प्रहृष्टतनूरुहः प्रणम्य शिरसा देव्यै सीतायै प्रत्यभाषत प्रत्यक्षमेव भवतां महेन्द्राग्रात् खमाप्लुतः उदधेर दक्षिणं पारं कांक्षमाणः समाहितः गच्छ तस्य हि मे घोरं विघ्नरूपमिवाभवत् काञ्चनं शिखरं दिव्यं पश्यामि सुमनोहरं स्थितं पन्तानमावृत्य मेने विघ्नं च तं नगम् उपसंगम्यतं दिव्यं काञ्चनं नगसत्तमं कृता मे मनसा बुद्धिः भेत्तव्योऽयं मयेति च प्रहतं च मया तस्य लाङ्गूलेन महागिरेः शिखरं सूर्यसंकाशं व्यशीर्यत सहस्रधा व्यवसायं च तं बुद्ध्वा सहोवाच महागिरिः पुत्रेति मधुरां वाणीं मनः प्रह्लादयन्निव पितृव्यं चापि मां विद्धि सखायं मातरिष्वनः मैनाकमिति विख्यातं निवसन्तं महोदधौ पक्षवन्तः पुरा पुत्र बभूवु पर्वतोत्तमाः छन्दतः पृथिवीं चेरुः बाधमानाः समन्ततः श्रुत्वा नगानां चरितं महेन्द्रपाकशासनः चिच्छेद भगवान् पक्षान् वज्रेणैषां सहस्रशः अहं तु मोक्षितस्तस्मात् तव पित्रा महात्मना मारुतेन तदा वत्स प्रक्षिप्तोऽस्मि महार्णवे रामस्य च मया साह्ये वर्तितव्यमरिन्दम रामो धर्मभृतां श्रेष्ठो महेन्द्रसमविक्रमः एतच्छ्रुत्वा वचस्तस्य मैनाकस्य महात्मनः कार्यमावेद्य तु गिरेः उद्यतं च मनो मम तेन चाहमनुज्ञातो मैनाकेन महात्मना स चाप्यन्तर्हितः शैलो मानुषेण वपुष्मता शरीरेण महाशैलः शैलेन च महोदधौ उत्तमं जवमास्थाय शेषं पन्थानमास्थितः ततोऽहं सुचिरं कालं वेगेनाभ्यगमं पथि ततः पश्याम्यहं देवीं सुरसां नागमातरं समुद्रमध्ये सा देवी वचनं माम भाषत मम भक्षप्रदिष्टस्त्वम् अमरैर्हरिसत्तम अतस्त्वां भक्षयिष्यामि विहितस्त्वं चिरस्य मे एवमुक्तः सुरसया प्राञ्जलिप्रणतस्थितः विवर्णवदनो भूत्वा वाक्यं चेदमुदीरयन् रामो दाशरथिश्रीमान् प्रविष्टो दण्डकावनं लक्ष्मणेन सह भ्रात्रा सीतया च परन्तपः तस्य सीताहृता भार्या रावणेन दुरात्मना तस्याः सकाशं दूतोऽहं गमिष्ये रामशासनात् कर्तुमर्हसि रामस्य साहाय्यं विषये सति अथवा मैथिलीं दृष्ट्वा रामं चाक्लिष्टकारिणम् आगमिष्यामि ते वक्त्रं सत्यं प्रतिशृणोमि ते एवमुक्ता मया सा तु सुरसा कामरूपिणी अब्रवीन्नातिवर्तेत कश्चिदेशवरो मम एवमुक्तः सुरसया दशयोजनमायतः ततोऽर्धगुणविस्तारो बभूवाहं क्षणेन तु मत्प्रमाणाधिकं चैव व्यादितं तु मुखं तया तद्दृष्ट्वा व्याधितं चास्यं ह्रस्वं ह्यकरवं वपुः तस्मिन् मुहूर्ते च पुनः बभूवाङ्गुष्ठमात्रकः अविपत्याशु तद्वक्त्रं निर्गतोऽहं ततः क्षणात् अब्रवीत् सुरसा देवी स्वेन रूपेण मां पुनः अर्थसिद्ध्यै हरिश्रेष्ठ गच्छ सौम्य यथा सुखं समानय च वैदेहीं राघवेण महात्मना सुखी भव महाबाहो
प्रीतास्मि तव वानरा ततोहं साधु साध्विति सर्वभूतैः प्रशंसितः ततोऽन्तरिक्षं विपुलं प्लुतोहं गरुडो यथा छाया मे निगृहीता च न च पश्यामि किंचन सोऽहं विगतवेगस्तु दिशो दश विलोकयन् न किंचित् तत्र पश्यामि येन मेपहृता गतिः ततो मे बुद्धिरुत्पन्ना किन्नाम गगने मम ईदृशो विघ्न उत्पन्नो रूपं यत्र न दृश्यते अधो भागेन मे दृष्टिः शोचता पातिता मया ततो द्राक्षमहं भीमां राक्षसीं सलिलेशयां प्रहस्य च महानादं उक्तोऽहं भीमया तया अवस्थितमसंभ्रान्तम् इदं वाक्यमशोभनं क्वासि गन्ता महाकाय क्षुधिताया ममेप्सितः भक्षप्रीणय मे देहं चिरमाहारवर्जितं बाढमित्येव तां वाणीं प्रत्यगृह्णामहं ततः आस्य प्रमाणादधिकं तस्याकायमपूरयं तस्याश्चास्यं महद्भीमं वर्धते मम भक्षणे न च मां सातु बुबुधे मम वा निकृतं कृतं ततोऽहं विपुलं रूपं संक्षिप्य निमिषान्तरात् तस्या हृदयमादाय प्रपतामि नभस्थलं सा विसृष्टभुजा भीमा पपातलवणाम्भसी मया पर्वतसङ्काशा निकृत्तहृदया सती शृणोमि खगतानां च सिद्धानां चारणैः सह राक्षसी सिंहिका भीमा क्षिप्रं हनुमता हता तां हत्वा पुनरेवाहं कृत्यमात्ययिकं स्मरन् गत्वा चाहं महाध्वानं पश्यामि नगमण्डितं दक्षिणं तीरमुदधेर्लङ्का यत्र च सा पुरी अस्तं दिनकरे याते रक्षसां निलयं पुरं प्रविष्टोऽहम् अविज्ञातो रक्षोभिर्भीमविक्रमैः तत्र प्रविशतश्चापि कल्पान्तघनसन्निभा अट्टहासं विमुञ्चन्ती नारीकाप्युत्थिता पुरः जिघांसन्तीं ततस्तां तु ज्वलदग्निशिरोरुहां सव्यमुष्टिप्रहारेण पराजित्य सुभैरवां प्रदोषकाले प्रविशं भीतयाहं तयोदितः अहं लङ्कापुरीवीर निर्जिता विक्रमेण ते यस्मात् तस्माद् विजेतासि सर्वरक्षांशेषतः तत्राहं सर्वरात्रं तु विचिन्वन् जनकात्मजां रावणान्तःपुरगतो न चापश्यं सुमध्यमां ततः सीतामपश्यंस्तु रावणस्य निवेशने शोकसागरमासाद्य न पारमुपलक्षये शोचता च मया दृष्टं प्राकारेण समावृतं काञ्चनेन विकृष्टेन गृहोपवनमुत्तमं सप्राकारमवप्लुत्य पश्यामि बहुपादपम् अशोकवनिकामध्ये शिंशपापादपो महान् तमारुह्य च पश्यामि काञ्चनं कदलीवनम् अदूरे शिंशपावृक्षात् पश्यामि वरवर्णिनीं श्यामां कमलपत्राक्षीम् उपवासकृशाननां तदेकवासः संवीतां रजोद्वस्तशिरोरुहां शोकसन्तापदीनाङ्गी शीतां भर्तृहिते स्थितां राक्षसीभिर्विरूपाभिः क्रूराभिरभिसंवृतां मांसशोणितभक्षाभिः व्याघ्रीभिर्हरिणीमिव सा मया राक्षसी मध्ये तर्जमाना मुहुर्मुहुः एकवेणीधरादीना भर्तृचिन्तापरायणा भूमिशय्या विवर्णाङ्गी पद्मिनी वहिमागमे रावणाद्विनिवृत्तार्था मर्तव्यकृतनिश्चया कथञ्चिन् मृगशाबाक्षी तूर्णमासादिता मया तां दृष्ट्वा तादृशीं नारीं रामपत्नीं यशस्विनीं
तत्रैव शिंशपावृक्षे पश्यन्नहम् अवस्थितः ततो हलहला शब्दं काञ्चीनूपुरमिश्रितं शृणोम्यधिक गंभीरं रावणस्य निवेशने ततोहं परमोद्विग्नः स्वरूपं प्रतिसंहरन् अहं तु शिंशपावृक्षे पक्षीव गहने स्थितः ततो रावणदाराश्च रावणश्च महाबलः तं देशं समनुप्राप्ता यत्र सीता भवत्स्थिता तद्दृष्ट्वाथ वरारोहा सीता रक्षो गणेश्वरं संकुच्योरुस्थनौ पीनौ बाहुभ्यां परिरभ्य च पित्रस्तां परमोद्विग्नां वीक्षमाणां ततस्ततः त्राणं किञ्चिदपश्यन्तीं वेपमानां तपस्विनीं तामुवाच दशग्रीवः सीतां परमदुःखिताम् अवाक्षिरा प्रपतितो बहुमन्यस्वभामिनी यदि चेत्त्वं तु दर्पान् मां नाभिनन्दसि गर्विते द्वौ मासावन्तरं सीते पास्यामि रुधिरं तव एतच्छ्रुत्वा वचस्तस्य रावणस्य दुरात्मनः उवाच परमक्रुद्धा सीतावचनमुत्तरम् राक्षसाधमरामस्य भार्यां ममित तेजसः इक्ष्वाकुकुलनाथस्य स्नुषां दशरथस्य च अवाच्यं वदतो जिह्वा कथं न पतिता तव किं स्विद्वीर्यं तवानार्य यो मां भर्तुरसन्निधौ अपहृत्यागतः पाप तेनादृष्टो महात्मना न त्वं रामस्य सदृशो दास्येऽप्यस्य नु युज्यसे अजेयः सत्यवादी च रणश्लाघी च राघवः जानक्यापरुषं वाक्यम् एवमुक्तो दशाननः जज्ज्वालसहसा कोपात् चितास्त इव पावकः विवृत्य नयने क्रूरे मुष्टिमुद्यम्य दक्षिणं मैथिलीं हन्तुमारब्धः स्त्रीभिर्हाहाकृतं तदा स्त्रीणां मध्यात् समुत्पत्य तस्य भार्या दुरात्मनः वरा मन्दोदरी नाम तया स प्रतिषेधितः उक्तश्च मधुरां वाणीं तया स मदनार्दितः सीतया तव किं कार्यं महेन्द्रसमविक्रमा देवगन्धर्वकन्याभिः यक्षकन्याभिरेव च सार्धं प्रभो रमस्वेह सीतया किं करिष्यसि ततस्ताभिः समेताभिः नारीभिः स महाबलः प्रसाद्य सहसानीतो भवनं स्वं निशाचरः याते तस्मिन् दशग्रीवे राक्षस्यो विकृताननाः सीतां निर्भत्स्ययामासुः वाक्यैक्रूरैः सुदारुणैः तृणवद्भाषितं तासां गणयामास जानकी तर्जितं च तदा तासां सीतां प्राप्य निरर्थकं वृथागर्जितनिश्चेष्टा राक्षस्य पिशिताशनाः रावणाय शशंसुस्ताः सीताव्यवसितं महते ततस्ताः सहिताः सर्वा विहताशा निरुद्यमाः परिक्षिप्य समन्तात्तां निद्रावशम् उपागताः तासु चैव प्रसुप्तासु सीता भर्तृहिते रता विलप्य करुणं दीना प्रशुशोच सुदुःखिता तासां मध्यात् समुत्थाय त्रिजटावाक्यमब्रवीत् आत्मानं खादत क्षिप्रं न सीता विनशिष्यति जनकस्यात्मजा साध्वी स्नुषा दशरथस्य च स्वप्नो ह्यद्य मया दृष्टो दारुणो रोमहर्षणः रक्षसां च विनाशाय भर्तुरस्याजयाय च अलमस्मान् परित्रातुं राघवात् राक्षसीगणम् अभियाचाम वैदेहीं एतद्धि मम रोचते तस्या ह्येवं विधः स्वप्नो दुःखिताया प्रदृश्यते सा दुःखैर्विविधैर्मुक्ता सुखमाप्नोत्यनुत्तमं प्रणिपात प्रसन्ना हि मैथिली जनकात्मजा।
ततस्साह्रीमती बाला भर्तुर्विजयहर्षिता अवोचद्यदि तत्तथ्यं भवेयं शरणं हिवः तां चाहं तादृशीं दृष्ट्वा सीताया दारुणां दशां चिन्तयामास विक्रांतो न च मे निर्वृतं मनः संभाषणार्थं च मया जानक्याश्चिन्तितो विधिः इक्ष्वाकूणां हि वंशस्तु ततो मम पुरस्कृतः श्रुत्वा तु गदितां वाचं राजर्षिगणपूजितां प्रत्यभाषत मां देवी बाष्पैः पिहितलोचना कस्त्वं केन कथं चेह प्राप्तो वा नरपुङ्गव का च रामेण ते प्रीतिः तन्मे शंसितुमर्हसि तस्यास्तद्वचनं श्रुत्वा ह्यहं यप्यब्रवं वचः देवी रामस्य भर्तुस्ते सहायो भीमविक्रमः सुग्रीवो नाम विक्रांतो वानरेन्द्रो महाबलः तस्य मां विद्धि भृत्यं त्वं हनुमन्तमिहागतं भर्त्राहं प्रेषितस्तुभ्यं रामेणाक्लिष्टकर्मणा इदं च पुरुषव्याघ्रः श्रीमान् दाशरथि स्वयं अङ्गुलीयम् अभिज्ञानम् अदात्तुभ्यं यशस्विनी तदिच्छामि त्वया ज्ञप्तं देवि किं करवाण्यहं रामलक्ष्मणयोः पार्श्वं नयामि त्वां किमुत्तरम् एतच्छ्रुत्वा विदित्वा च सीता जनकनन्दिनी आह रावणमुत्साद्य राघवो मां नयत्विति प्रणम्य शिरसा देवीम् अहमार्यामनिन्दितां राघवस्य मनोह्लादम् अभिज्ञानमयाचिषम् अथ मामब्रवीत् सीता गृह्यतामयमुत्तमः मणिर्येन महाबाहु रामस्त्वां बहुमन्यते इत्युक्त्वा तु वरारोहा मणिप्रवरमद्भुतं प्रायच्छत् परमोद्विग्ना वाचा मां सन्दिदेशः ततस्तस्यै प्रणम्याहं राजपुत्रैः समाहितः प्रदक्षिणं परिक्रामन् निहाभ्युद्गतमानसः उक्तोऽहं पुनरेवेदं निश्चित्य मनसा तया हनुमन् मम वृत्तान्तं वक्तुमर्हसि राघवे यथा श्रुत्वैव न चिरात् तावुभौ रामलक्ष्मणौ सुग्रीवसहितौ वीरा उपेयातां तथा कुरु यद्यन्यथा भवेदेतत् द्वौ मासौ जीवितं मम न मां द्रक्ष्यति काकुत्स्थो म्रिये साहमनाथवत् तच्छ्रुत्वा करुणं वाक्यं क्रोधो माम् अभ्यवर्तता उत्तरं च मया दृष्टं कार्यशेषमनन्तरं ततो वर्धतमेकायः तदा पर्वतसन्निभः युद्धकाङ्क्षीवनं तच्च विनाशयितुमारभे तद्भग्नं वनषण्डं तु भ्रान्तत्रस्तमृगद्विजं प्रतिबुद्धा निरीक्षन्ते राक्षस्यो विकृताननाः मां च दृष्ट्वा वने तस्मिन् समागम्य ततस्ततः ताः समभ्यागताः क्षिप्रं रावणाय च चक्षिरे राजन् वनमिदं दुर्गं तव भग्नं दुरात्मना वानरेण ह्यभिज्ञाय तव वीर्यं महाबल दुर्बुद्धेस्तस्य राजेन्द्र तव विप्रियकारिणः वधमाज्ञापय क्षिप्रं यथासौ विलयं व्रजेत् तच्छ्रुत्वा राक्षसेन्द्रेण विसृष्टा भृशदुर्जयाः राक्षसा किङ्करा नाम रावणस्य मनोनुगाः तेषामशीतिसाहस्रं शूलमुद्गरपाणिनां मया तस्मिन् वनोद्देशे परिघेन निषूदितं तेषां तु हतशेषाये ते गत्वा लघुविक्रमाः निहतं च महत्सैन्यं रावणाया च चक्षिरे ततो मे बुद्धिरुत्पन्ना चैत्यप्रासादमाक्रमं तत्रस्थान् राक्षसान् हत्वा शतं स्तम्भेन वै पुनः ललामभूतो लङ्कायाः स च विध्वंसितो मया
ततप्रहस्तस्य सुतं जम्बुमालिनमादिशत् राक्षसैर्बहुभिः सार्धं घोररूपैर्भयानकैः तमहं बलसम्पन्नं राक्षसं रणकोविदं परिघेनातिघोरेण सूदयामि सहानुगम्। तच्छ्रुत्वा राक्षसेन्द्रस्तु मन्त्रिपुत्रान् महाबलान् पदाति बलसम्पन्नान् प्रेषयामास रावणः परिघेणैव तान् सर्वान् नयामि यमसाधनम्। मन्त्रिपुत्रान् हतान् श्रुत्वा समरे लघुविक्रमान् पञ्चसेनाग्रगाञ्चूरान् प्रेषयामास रावणः तानहं सहसैन्यान् वै सर्वानेवाभ्यसूदयम्। ततः पुनर्दशग्रीवः पुत्रमक्षं महाबलं बहुभिराक्षसैः सार्धं प्रेषयामास रावणः तं तु मन्दोदरीपुत्रं कुमारं रणपण्डितं सहसाखं समुत्क्रान्तं पादयोश्च गृहीतवान् तमासीनं शतगुणं भ्रामयित्वा व्यपेशयम्। तमक्षमागतं भग्नं निशम्य स दशाननः तत इन्द्रजितं नाम द्वितीयं रावणसुतं व्याधिदेश सुसंक्रुद्धो बलिनं युद्धधर्मदं। तच्चाप्यहं बलं सर्वं तं च राक्षसपुङ्गवं नष्टो जसं रणे कृत्वा परं हर्षमुपागमं। महता हि महाबाहुः प्रत्ययेन महाबलः प्रेषितो रावणेनैव सह वीरैर्मदोत्कटैः सोऽविषह्यं हि मां बुद्ध्वा स्वसैन्यं चावमर्दितं ब्राह्मेणास्त्रेण स तु मां प्राबध्नाच्चातिवेगितः रज्जुभिश्चाभिबध्नन्ति ततो मां तत्र राक्षसाः रावणस्य समीपं च गृहीत्वा मामुपानयन्। दृष्ट्वा सम्भाषितश्चाहं रावणेन दुरात्मना पृष्टश्च लङ्कागमनं राक्षसानां च तं वधं तत्सर्वं च मया तत्र सीतार्थमिति जल्पितं तस्यास्तु दर्शनाकाङ्क्षी प्राप्तस्त्वद्भवनं विभो। मारुतस्यौरसः पुत्रो वानरो हनुमानहं रामदूतं च मां विद्धि सुग्रीवसचिवं कपिं सोऽहं दूत्येन रामस्य त्वत्सकाशमिहागतः। सुग्रीवश्च महातेजाः सत्त्वां कुशलमब्रवीत् धर्मार्थकामसहितं हितं पथ्यमुवाच च। वसतो ऋष्यमूके मे पर्वते विपुलद्रुमे राघवो रणविक्रान्तो मित्रत्वं समुपागतः तेन मे कथितं राज्ञा भार्या मे रक्षसा हृता तत्र साहाय्यमस्माकं कार्यं सर्वात्मना त्वया। मया च कथितं तस्मै वालिनश्च वधं प्रति तत्र साहाय्यहेतोर्मे समयं कर्तुमर्हसि। वालिना हृतराज्येन सुग्रीवेण सह प्रभुः चक्रेऽग्निसाक्षिकं सख्यं राघवः सह लक्ष्मणः तेन वालिनमुत्पाट्य शरेणैकेन संयुगे वानराणां महाराजः कृतस्स प्लवतां प्रभुः तस्य साहाय्यमस्माभिः कार्यं सर्वात्मनात्विह तेन प्रस्थापितस्तुभ्यं समीपमिह धर्मतः। क्षिप्रमानीयतां सीता दीयतां राघवाय च यावन्न हरयो वीरा विधमन्ति बलं तव वानराणां प्रभावो हि न केन विदितः पुरा देवतानां सकाशं च ये गच्छन्ति निमन्त्रिताः इति वानरराजस्त्वाम् आहेत्यभिहितो मया। मामैक्षत ततः क्रुद्धः चक्षुषा प्रदहन्निव तेन वद्योऽहमाज्ञप्तो रक्षसा रौद्रकर्मणा मत्प्रभावमविज्ञाय रावणेन दुरात्मना ततो विभीषणो नाम तस्य भ्राता महामतिः।
तेन राक्षसराजोऽसौ याचितो मम कारणात् नैवं राक्षसशार्दूल त्यज्यतामेष निश्चयः राजशास्त्रव्यपेतो हि मार्गः संसेव्यते त्वया दूतवध्यानदृष्टा हि राजशास्त्रेषु राक्षसा दूतेन वेदितव्यं च यथार्थं हितवादिना सुमहत्यपराधेऽपि दूतस्यातुलविक्रमा विरूपकरणं दृष्टं न वधोऽस्तीह शास्त्रतः विभीषणेनैव मुक्तो रावणः सन्दिदेशतान् राक्षसानेतदेवास्य लाङ्गूलं दह्यतामिति ततस्तस्य वचः श्रुत्वा मम पुच्छं समन्ततः वेष्टितं शणवल्कैश्च जीर्णैः कार्पासजैः पटैः राक्षसाः सिद्धसन्नाहाः ततस्ते चण्डविक्रमाः तदा दहन्त मे पुच्छं निघ्नन्तः काष्ठमुष्टिभिः बद्धस्य बहुभिः पाशैः यन्त्रितस्य च राक्षसैः न मे पीडा भवेत् काचित् दिधृक्षोर्नगरीं दिवा ततस्ते राक्षसाशूरा बद्धं मामग्निसंवृतम् अघोषयन् राजमार्गे नगरद्वारमागताः ततोऽहं सुमहद्रूपं संक्षिप्य पुनरात्मनः विमोचयित्वा तं बन्धं प्रकृतिस्थस्थितः पुनः आयसं परिघं गृह्य तानि रक्षांस्य सूदयं ततस्तन्नगरद्वारं वेगेनाप्लुतवानहं पुच्छेन च प्रदीप्तेन तां पुरीं साट्टगोपुरां दहाम्यहम् असम्भ्रान्तो युगान्ताग्निरिव प्रजाः विनष्टा जानकी व्यक्तं न ह्यदग्धस्प्रदृश्यते लङ्कायां कश्चिदुद्देशः सर्वा भस्मीकृता पुरी दहता च मया लङ्कां दग्धासीता न संशयः रामस्य हि महत्कार्यं मयेदं वितथीकृतम् इति शोकसमाविष्टश्चिन्ताम् अहमुपागतः अथाहं वाचमश्रौषं चारणानां शुभाक्षरां जानकी न च दग्धेति विस्मयो दन्तभाषिणां ततो मे बुद्धिरुत्पन्ना श्रुत्वा ताम् अद्भुतां गिरम् अदग्धा जानकीत्येव निमित्तैश्चोपलक्षिता दीप्यमाने तुलाङ्गूले न मां दहति पावकः हृदयं च प्रहृष्टं मे वाताः सुरभिगन्धिनः तैर्निमित्तैश्च दृष्टार्थैः कारणैश्च महागुणैः ऋषिवाक्यैश्च सिद्धार्थैः अभवं हृष्टमानसः पुनर्दृष्ट्वा च वैदेहीं विसृष्टश्च तया पुनः ततः पर्वतमासाद्य तत्रारिष्टमहं पुनः प्रतिप्लवनमारेभे युष्मद्दर्शनकाङ्क्षया ततः पवनचन्द्रार्कसिद्धगन्धर्वसेवितं पन्थानमहमाक्रम्य भवतो दृष्टवानिह राघवस्य प्रभावेण भवतां चैव तेजसा सुग्रीवस्य च कार्यार्थं मया सर्वम् अनुष्ठितम् एतत् सर्वं मया तत्र यथावदुपपादितम् अत्र यन्न कृतं शेषं तत्सर्वं क्रियतामिति इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे हनुमत्वृत्तानुकथनं नाम अष्टपञ्चाशः सर्गः एकोनषष्टितमः सर्गः अनन्तरकार्यप्ररोचनम् एतदाख्यायतत्सर्वं हनुमान् मारुतात्मजः भूयः समुपचक्राम वचनं वक्तुमुत्तरम् सफलो राघवोद्योगः सुग्रीवस्य च सम्भ्रमः शीलमासाद्य सीताया मम च प्रवणं मनः तपसा धारयेन्लोकान् क्रुद्धो वा निर्दहेदपि
सर्वथाति प्रवृद्धोऽसौ रावणो राक्षसाधिपः तस्य तां स्पृशतो गात्रं तपसा न विनाशितं न तदग्निशिखा कुर्यात् संस्पृष्टा पाणिना सती जनकस्यात्मजा कुर्याद्यत्क्रोध कलुषीकृता जाम्बवत् प्रमुखान् सर्वान् अनुज्ञाप्य महाहरीन् अस्मिन्नेवं गते कार्ये भवतां च निवेदिते न्याय्यं स्म सह वैदेह्या द्रष्टुं तौ पार्थिवात्मजौ अहमेकोऽपि पर्याप्तः सराक्षसगणां पुरीं तां लङ्कां तरसा हन्तुं रावणं च महाबलम् किं पुनः सहितो वीरैः बलवद्भिकृतात्मभिः कृतास्त्रैः प्लवगैः शूरैः भवद्भिर्विजयैषिभिः अहं तु रावणं युद्धे ससैनं सपुरःसरं सहपुत्रं वधिष्यामि सहोदरयुतं युधि ब्राह्मैन्द्रं च रौद्रं च वायव्यं वारुणं तथा यदि शक्रजितोऽस्त्राणि दुर्निरीक्ष्याणि संयुगे तान्यहं विधमिष्यामि निहनिष्यामि राक्षसान् भवताम् अभ्यनुज्ञातो विक्रमो मे ऋणधितं मया तुला विसृष्टा हि शैलवृष्टिर्निरन्तरा देवानापि रणे हन्यात् किं पुनस्तान्निशाचरान् सागरोऽप्यतियाद्वेलां मन्दरप्रचलेदपि न जाम्बवन्तं समरे कम्पयेदरिवाहिनी सर्वराक्षससङ्घानां राक्षसा ये च पूर्वकाः अलमेको विनाशाय वीरो वालिसुतकपिः पनसस्योरुवेगेन नीलस्य च महात्मनः मन्दरोऽपि विशीर्येत किं पुनर्युधिराक्षसाः सदेवासुरयक्षेषु गन्धर्वो रगपक्षिषु मैन्दस्य प्रतियोद्धारं शंशत दिविदस्य वा अश्विपुत्रो महाभागावेतो प्लवगसत्तमौ एतयोः प्रतियोद्धारं न पश्यामि रणाजिरे पितामहवरोत्सेकात् परमं दर्पमास्थितौ अमृतप्राशिनावेतौ सर्ववानरसत्तमौ अश्विनोर्माननार्थं हि सर्वलोकपितामहः सर्वावध्यत्वमतुलम् अनयोर्दत्तवान् पुरा वरोत्सेकेन मत्तौ च प्रमथ्यमहतीं चमुं सुराणामृतं वीरौ पीतवन्तौ प्लवङ्गमौ एतावेव हि संक्रुद्धौ सवाजिरथकुञ्जरां लङ्कां नाशयितुं शक्तौ सर्वे तिष्ठन्तु वानराः मयैव निहता लङ्का दग्धा भस्मीकृता पुनः राजमार्गेषु सर्वत्र नाम विश्रावितं मया जयत्यति बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः अहं कोसलराजस्य दासपवनसम्भवः हनुमानिति सर्वत्र नाम विश्रावितं मया अशोकवनिकामध्ये रावणस्य दुरात्मनः अधस्तात् शिंशपावृक्षे साध्वी करुणमास्थिता राक्षसीभिः परिवृता शोकसन्तापकर्षिता मेघलेखा परिवृता चन्द्रलेखेव निष्प्रभा अचिन्तयन्ती वैदेही रावणं बलदर्पितं पतिव्रता च शुश्रोणी अवष्टब्धा च जानकी अनुरक्ता हि वैदेही रामं सर्वात्मना शुभा अनन्यचित्ता रामे च पौलोमीव पुरन्दरे तदेकवासः संवीता रजोद्वस्ता तथैव च शोकसन्तापदीनाङ्गी सीता भर्तृहिते रता सा मया राक्षसी मध्ये तर्जमाना मुहुर्मुहुः राक्षसीभिर्विरूपाभिः दृष्टा हि प्रमदावने एकवेणीधरादीना भर्तृचिन्तापरायणा अधशय्या विवर्णाङ्गी
पद्मिनी वहिमागमे रावणादि विनिवृत्तार्था मर्तव्य कृत निश्चया कथंचिन् मृगशाबाक्षी विश्वासम् उपपादिता ततः संभाषिता चैव सर्वमर्थं च दर्शिता राम सुग्रीव सख्यं च श्रुत्वा प्रीतिम् उपागता नियतः समुदाचारो भक्तिर्भर्तरि चोत्तमा यन्न हन्ति दशग्रीवं समहात्मा दशाननः निमित्तमात्रं रामस्तु वधे तस्य भविष्यति सा प्रकृत्यैव तन्वंगी तद्वियोगाच्चकर्षिता प्रतिपत्पाठशीलस्य विद्येव तनुतां गता एवमास्ते महाभागा सीताशोकपरायणा यदत्र प्रतिकर्तव्यं तत्सर्वं उपपाद्यताम् इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुंदरकांडे अनन्तरकार्यप्ररोचनं नाम एकोनषष्टितमः सर्गः षष्टितमः सर्गः अंगदजाम्बवत्संवादः तस्य तद्वचनं श्रुत्वा वालिसूनुरभाषत अयुक्तं तु विना देवीं दृष्टवद्भिश्च वानराः समीपं गन्तुमस्माभिः राघवस्य महात्मनः दृष्टा देवी न चानीता इति तत्र निवेदनम् अयुक्तमिव पश्यामि भवद्भिख्यातविक्रमैः नहि न प्लवने कश्चिन्नापि कश्चित् पराक्रमे तुल्यः सामरदैत्येषु लोकेषु हरिसत्तमाः तेष्वेवं हतवीरेषु राक्षसेषु हनूमता किमन्यदत्र कर्तव्यं गृहीत्वा यामजानकीं रामलक्ष्मणयोर्मध्ये न्यस्यामजनकात्मजां किं व्यलीकैस्तुतान् सर्वान् वानरान् वानरर्षभान् वयमेव हि गत्वा तान् हत्वा राक्षसपुङ्गवान् राघवं द्रष्टुमर्हामः सुग्रीवं सह लक्ष्मणं तमेवं कृतसङ्कल्पं जाम्बवान् हरिसत्तमः उवाच परमप्रीतो वाक्यमर्थवदर्थवित् नैषा बुद्धिर्महाबुद्धे यद्ब्रवीषि महाकपे विचेतुं वयमाज्ञप्ता दक्षिणां दिशमुत्तमां नानेतुं कपिराजेन नैव रामेण धीमता कथं चिन्निर्जितां सीताम् अस्माभिर्नाभिरोचयेत् राघवो नृपशार्दूलः कुलं व्यपदिशन् स्वकं प्रतिज्ञाय स्वयं राजा सीताविजयमग्रतः सर्वेषां कपिमुख्यानां कथं मिथ्याकरिष्यति विफलं कर्म च कृतं भवेत्तुष्टिर्न तस्य च वृथा च दर्शितं वीर्यं भवेद्वानरपुङ्गवाः तस्मात् गच्छाम वै सर्वे यत्र रामः स लक्ष्मणः सुग्रीवश्च महातेजाः कार्यस्यास्य निवेदने न तावदेषा मतिरक्षमानो यथा भवान् पश्यति राजपुत्र यथा तु रामस्य मतिर्निविष्टा तथा भवान् पश्यतु कार्यसिद्धिम् इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे अङ्गदजाम्बवत्संवादो नाम षष्टितमः सर्गः